नमामि ससिनं सोमं सम्भरमुकुटभूषणं धरणे गर्भसम्भूतं च विद्युत्कान्तिसम्प्रभं कुमारशक्तिहन्तं च मङ्गलं प्रणयाम्यहं। दधिसङ्गतुसाराभ्यं क्षीरदानं सम्भवं नमामि ससिनं सोमं सम्मरमुकुटभूषणं धरणे गर्भसम्भूतं च विद्युत्कान्तिसम्भ्रमं कुमारशक्तिहंसं च मङ्गलं प्रणयाम्यहं। प्रियङ्गां कलिश्यामं रूपेण प्रतं बुद्धं स्वं स्वं बुद्धं प्रयाम्यहं। स्वपूजितेष्णार्थहं स्वपूजिः दिवेदिसुन्दराहं दृश्यादोपरान्तोऽहं मङ्गलाहं रमणाहं विभूष्टाहं तत्पश्चादोपरान्तोऽहं लिहुं ब्रह्मामुरारी दुर्गान्धुरारी भानुदेह बन्धोदबद्ध गुरोर्शुक्राशनिराहुकेतवा सर्वे ग्रहाः शान्तिकरा भवन्तु। स्वपूजितेष्णार्थां दिवे रमणाहं तदेव मस्वाहा। स्वपूजितेष्णार्थाः दिवे दिवे सुन्दराहं उपरान्तोऽहं मङ्गलकरणाहं।